शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत्सर्वविघ्नोपशान्दये नमोऽस्त्वनन्दाय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः शान्दाकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानामादिभूताय भूभृदे अनेकरूपरूपाय विष्णवे प्रभविष्णवे ॐ नमो भगवते वासुदेवाय ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभो भूतकृद्भूतभृद्भावो भुदा भूतात्मा भूतभावना भुदा पूतात्मा परमात्मा च मुक्तानां परमागति अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरा नारसिंहवपुः श्रीमान् केशवपुरुषोत्तमा पुरुषोत्तमा सर्वः शर्वः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरा स्वयम्भूशम्भुरादित्यः पुष्कराक्षो महास्वना अनादिनिधनो धाता विधाता धातुरुत्तमा अप्रमेयो ऋषि केशापत्मनाभो मरप्रभो विश्वकर्मा मनुस्त्वष्टस्थविष्टस्तविरो ध्रुव शाश्वतः कृष्णो लोहिताक्षप्रदर्धन प्रभूदस्त्रिगकुब्दामा पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदन ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमा अनुत्तमो दुराधर्ष कृतज्ञकृतिरात्मवान् सुरेशरणं शर्म विश्वरेता प्रजा भव अजः सर्वेश्वरः सिद्धिद्धि सर्वादिरच्युता वृषा कपिरमे आत्मा सर्वयोगविनिःसृता वसुर्वसुमना सत्यः समात्मा संमितः समा अमोघ पुण्ढरी काक्षो वृषकर्मा व्रिश वृषाकृति रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वसेनो जनार्धना वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कवि लोकाध्यक्ष सुराध्यक्षो कृता कृता चतुरात्मा चतुर्व्यूहच्चतुर्दंष्टच्चतुर्भुजा भ्राजिष्णुर्भोजनं भोक्ता च अनघो विजयो जेता विश्वयोनिपुनर्वसु उपेन्द्रवामनप्रांशुरमोघशुचिरूर्जिता अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यम वेद्यो वैद्यः सदा योगी वीरहा माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबला महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युती अनिर्देश्य वपु श्रीमानमे आत्मा महादृदृ महेश्वासो मही भर्ता श्रीनिवासः सदाङ्गति अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पति मरीचिर्दमनोऽ हंस सुपर्णो भुजगोत्तम हिरण्यनाभः सुतपा पद्मनाभप्रजापति अमृत्युः सर्वदृक्सिंहसन्धादा सन्धिमान् स्थिरा अजो शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमा निमिषो निमिष स्रग्गी वाचस्पदिरुदारधि अग्रणिर्ग्रामणि श्रीमान् न्यायो नेता समीरणा सहस्रमूर्धा विश्वात्मा सहस्राक्षःसहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दन अहसंवर्तगो वन्निरनिनो धरणीधरा सुप्रसादप्रसन्नात्मा विश्वदृग्गिश्वभुग्भो सत्कर्ता सत्कृतः साधुर्जन्युर्नारायणो नरा असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्युचि सिद्धार्थसिद्धसङ्गल्पसिद्धिदस्सिद्धिसाधना वृषभो वृषभ वृषपर्वा वृषोदरा वर्धनो विविक्त श्रुति सागर सुभुजो दुर्धरो वाक्मी महेन्द्रो वसुदो वसु नईकूपो बृहद्रूप शिपीष्ट प्रकाशन ओजस्तेजो प्रकाशात्मा प्रतापना ऋद्धस्पष्टाक्षरो मन्त्रचन्द्रांशुर्भास्करद्युति अमृतांशूद्भवो भानुशशबिन्दुसुरेश्वरा औषधं जगतः सेतुसत्यधर्मपराक्रमा भूतभव्यभवन्नाथ पवन पावनो कामः कामकृत्कान्दा कामकामप्रदप्रभु युगादिकृ युगावर्तो नैकमायो महाशना अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजेत् इष्टो विशिष्ट शिष्टेष्ट शिखण्डीनहुषो वृष क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरा अच्युतप्रथिदप्राणप्राणदो वासवानुज अपां निधिरधिष्ठानमप्रमत्तप्रतिष्ठित स्कन्धस्कन्धधरो दुर्यो वरदो वायुवाहन वासुदेवो बृहद्भानुरादिदेवः पुरनन्दर अशोकस्तारणस्तार शूरश्शौर्यर्जनेश्वर अनुकूलशतावर्तपत्नी पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षोगरुडध्वज अतुलशरभो भीमः सर् समयज्ञो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशना उद्भवक्षोभणो देव श्रीगर्भपरमेश्वर करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानसंस्थानस्थानदोध्रुवा परर्धि परमस्पष्टस्तुष्ट पुष्ट शुभेक्षणा रामो विरामो विरजो मार्गो नेयो नयो नयोनय वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमा वैगुण्ठपुरुषप्राणप्राणदप्रणवप्रधो हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरथोक्षज ऋतु परिग्रह उग्रसंवल्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तारस्तावरस्ताणुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधन अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामघ नक्षत्रनेमिर्नक्षत्रीक्षमक्षामसमीहना यज्ञयुज्यो महे सदाङ्गदे सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणा स्वापनः व्यापी नैकात्मा नैककर्मकृत् वल्सरो वल्सलो वल्सी रत्नगर्भोधनेश्वरा धर्मगुब्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञादा सहस्रां शुर्विधादाकृतलक्षणा गभस्तिनेमिस्सत्त्वस्थः सिंहो भूतमहेश्वरा आदिदेवो महादेवो देवेशो देवभृद्गुरो उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातना शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणा सोमपो मृतपः पुरुजित पुरुजित्पुरुसत्तमा विनयो जे सत्यसन्धो दाशार्ह सात्वताम्पति जीवो विनयिता साक्षी मुकुन्दोमितविक्रमा अम्भोनिधिर्नन्दात्मा महो दधिशयोऽन्ध अजो महार्ह स्वाभाव्यो जिदामित्रप्रमोदन आनन्दो नन्दनो नन्द सत्यधर्मात्रिविक्रमा महर्षी मे दिनीपति त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्धकृत् महावराहो गोविन्द सुषेणकनकाङ्गदी गुह्यो गुप्तचक्रगदाधरा वेधा वरुणो वारुणो वृक्षपुष्कराक्षो महामना भगवान् वनमाली हलायुधा, आदित्यो सत्तमा, सुधन्योगण्ठ परशुर्दारुणो द्रविणप्रदा दिवस्पृक् सर्वदृग् व्यासो निज त्रिसामा सामगः सामा निर्वाणम्भेषजम्भिषक् संयास कृक्षा निष्ठा शांति परायण शुभांगशा द्रष्टा कुदुवेशया गोहि गोपतिर्गोप्ता वृषभाक्षो वृषप्रिया अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेम कृच्छिवा श्रीवल्सवक्षा श्रीवास श्रीपति श्रीसे श्रीनिवास श्रीनिधि श्रीविभावन श्रीधर श्रीकर श्रेय श्रीमां लोकत्रेयाश्रेया स्वक्षस्वङ्गशदानन्दो नन्दिर्ज्योतिर्गणेश्वरा विजितात्मा विधेयात्मा संशय उदीर्ण सर्वतच्चक्षुर् अनीश शाश्वतस्थिरा भूषयो भूषणो भोधिर्विशोकशोकनाशन अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधना अनिरुद्धो प्रतिरथ प्रद्युं नोमितविक्रमा कालनेमिनिः वीरशौरिशूरजनेश्वरा त्रिलोकात्मा त्रिलोकेश केशवकेशिहा हरिः कामदेव कामपाल कामी कान्तकृतागमा अनिर्देश्य वपुर्विष्णुर्वीरो नन्दो धनञ्जय ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मविवर्धना ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रिया महाक्रमो महाकर्मा महातेजा महोरग महाकृदुर्महायज्वा महायज्ञो महाहवि。स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोदारणप्रिया पूर्णः पूरयिता पुण्यपुण्यकीर्तिरनामया मनोजवस्तीर्थकरो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमनाहवि सद्गतिस्सत्कृतिस्सत्ता शूरसेनो यदुः श्रेष्ठः सन्निवासः सुयामुना भूता वासो वासुदेवः सर्वा सुनिलयो नल दर्पहा दर्पदो दृप्तो दुर्धरोधा पराजिता विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्ति शतान एको नैकस्सवीं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सला सुवर्णवर्णो हे माङ्गो वराङ्गच्छन्दनाङ्गदे वीरहाविषमः शून्यो घृदा शीरचलच्छला अमानी मानदो मान्यो लोकस्वामी त्रिलोकध सुमेधा सुमेधाधजो धन्य सत्य धरा तेजो वृषो दुदीधरसर्वशस्त्रृद प्रग्रहो निग्रहो व्यग्रो नैक श्रृंगो गदाग्रज चतुर्मूर्ति चुर्बा चतुर्व्यूहच्चुर्गदी चुरात्मा चतुर्भाव चतुर्वेद विदा समावर्तो निवृत्तात्मा दुर्जे ओ दुरतिक्रमा दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्ग इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमा कृता उद्भवस् सुन्दरः सुन्दो रत्ननाभः सुलोचन अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वर महाहृदो महागर्तो महाभूतो महानिधि कुमुदकुन्दरकुन्द पर्जन्यपावनो निला अमृताशोऽमृतवपुस्सर्वज्ञः सर्वतोमुख सुलभ सुव्रतसिद्धशत्रुजिशत्रुतापन ्यग्रोधो दुम्बरोष्वत्त चाणोरान्ध्रनिषूदन सहस्रार्चिः सप्त जिह्वा सप्तैधा सप्तवाहन अमूर्तिर्नघो चिन्ध्यो भयकृद्भयनाशन अणुर्बृहत्कृशस्थूलो गुणभिण्र्गुणो महान् अधृत स्वधृदस्वास्य प्राग्वं शोवंशवर्धन भारभृत्कथितो योगी, योगी सर्वकामद आश्रमश्रमणक्षाम सुपर्नो वायुवाहन धनुर्धरो धनुर्डो दमैदापराजितसर्वसहो नियन्दात्विकसत्यसत्य धर्मपरायण अभिप्रायप्रियार्होर्ह प्रियकृत्प्रीतिवर्धन विहायसगतिर्ज्योति सुरुचिर्हुतभुविभु ಪ್ರವಿರ್ವಿರೋಚನ ಸೂರ್ಯ ಸವಿತೀಚನ ಅನಂದೋ ಹುದಭುಗ್ ಭೋಕ್ತ ಸುಗದೋ ನೈಗಜೋಗ್ರಜ ಅನಿರ್ವಿನ್ನ ಸದಾ ಲೋಕಾಧಿಷ್ಟುತ ಸನಾತನತಮ ಕಪಿಲ ಕಪಿರವ್ಯಯ ಸ್ವಸ್ತಿ ದಸ್ವಸ್ತಿಸ್ವಸ್ತಿ ಸ್ವಸ್ತಿ ಭುಕ್ಸ್ವಸ್ತಿ ದಕ್ಷಿಣ ಅರೌದ್ರ ಕುಂಧಲೀ ಚಕ್ರೀ ವಿಕ್ರಮ್ಯೂರ್ಜಿತ ಶಾಸನ शब्दादिकशब्दसः शिशिरः शर्वरीकर अक्रूर पेशलो दक्षो दक्षिणक्षमिणां वर विद्वत्तमो कीर्तन उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशन वीरः संदो जीवन अनन्दरूपो नन्द श्रीजितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिश अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुजिरांगद, जननो जनजन्मादिर्भीमो भीमपराक्रमा आधारनिलयो धाता पुष्पहासप्रजागर ऊर्ध्वग सत्पथाचारप्राणदप्रणवपण प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवन तत्व तक्त्व तत्वत्मा जन्म मृत्युराध भूर्भुवस्वस्थरुस्ता सबता प्रता यज्ञ यज्ज्वा येत्य ये यंगो यज्ञवाहनायृद्ञ युग्ञ साधना यज्ञाधकृद्ञगुह्यम च आत्मोनी स्वयं जाम गायन देवकी नन्दनस्रष्टा क्षिदीशपापनाशना शङ्खबृन्नन्दकी चक्रीशार्गधन्यगधादरा व्यथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधा श्री सर्वप्रहरणायुधा ॐ नम इति आत्मयोनि स्वयं जातो वैघानसामगायन देवकी नन्दनस्रष्टा पापनाशना शङ्खबृन्नन्दकी चक्री शार्गधन्वागदाधरा प्रधाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुध श्री सर्वप्रहरणायुधा ॐ ॐ नम इति आत्मयोनि स्वयं जातो वैघानः सामगायन देवकी नन्दन स्रष्टाक्षिदीशपापनाशन शङ्खभृन्नन्दकी चक्रीशार्गधन्वागदाधरा रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुध श्री सर्वप्रहरणायुध ॐ नम इति वनमाली गदी शार्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्ष उक्तो वनमाली गदी शाङ्गी शङ्घी छत्क्रीजनन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतो ॐ नमो भगवते वासुदेवाय